कौसल्या सुप्रजा राम पूर्वा संध्या प्रवर्तते उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमान्निकम् उत्तिष्ठ शेषशैलेश श्रीकरैः शिशिरैस्तव अपाङ्गैः पावनैः श्रीमन् अनुगृहीष्व मङ्गलैः उत्तिष्ठोत्तिष्ठ मे स्वामिन् उत्तिष्ठ द्वारकार्चिता उत्तिष्ठ द्वारकाद्रीश पद्मासद्मभुजान्तरा उत्तिष्ठ शेषशैलेश त्यज निद्रां दयानिधे उत्तिष्ठ मेदिनी पद्मा प्रेयसी प्राणवल्लभा उत्तिष्ठ कमले मातः उत्तिष्ठ कमलालये उत्तिष्ठ श्रीकरे देवी जगन्मङ्गलदेवता मातर्मधुद्विषदुरस्तनयुत्नुदीव्यत्सौदामिनी श्रुतजनोद्धरणैकशीले भक्त्यङ्कुरोद्गमविवृद्धि कृपासु वृष्टे श्रीनिवासदयिते तव सुप्रभातम् पद्मावती प्रियतम प्रणयाधिराजमूर्धाभिषिक्त निजवैभव भासमाने शेषाधिहर्म्यमणिमङ्गलदीपरेखे श्रीनिवासदयिते तव सुप्रभातम् आपत्प्रतिश्रुतसमर्पणबद्धसन्धाः श्रीवेङ्कटक्षितिभृतो गमने त्वशक्ताः त्वत्सेवया समुपयान्ति कृतार्थभावम् श्रीद्वारकाचलपते तव सुप्रभातम् कालातिपातघनसौरभमुद्गिरन्तः पार्श्वद्वयेऽपि वकुलाः विकसन्ति पूर्णम् कारुण्यमाश्रितजनेऽपि तथा विधन्ते श्रीद्वारकाचलपते तव सुप्रभातम् उच्छ्रायतस्तव हि गोपुरमत्र यात्रा प्राप्ताश्रिताक्षियुग निर्वृतिमादधानम् औन्नत्यमावहति भक्तजनस्य नूनम् श्रीद्वारकाचलपते तव सुप्रभातम् भृग्वत्रिकश्यपमरीचिभिरुक्तमार्गे शिष्योत्तमैः सुमहिते विखनो महर्षेः वैखानसाः खलु समर्चितुमागताः त्वां श्रीद्वारकाचलपते तव सुप्रभातम् रुचिगर्वहरं विलासैः उन्मीलयाक्षियुगमार्तिहरैरपाङ्गैः आनन्दयाश्रितजनं विनियुज्य कार्ये श्रीद्वारकाचलपते तव सुप्रभातम् त्वत्पूजनार्हकमलानि मनोहराणि स्वीयायतांशुभिरपूर्वविकासवन्ते तन्मन्नुदेति सुरवीणि गभस्तिमाली श्रीद्वारकाचलपते तव सुप्रभातम् त्वन्नीलनीरदमनोज्ञ शरीरसङ्गात् पीतावदात हरितारुणदीप्तियुक्ताम् भक्तादिदृक्षव इमे तव वैजयन्तीम् श्रीद्वारकाचलपते तव सुप्रभातम् त्वद्गोपुराग्रवर्णाञ्चलकोटरेषु पारावताः पिकशुकाः कलवासितैः स्वैः त्वां बोधयन्ति ननु वन्दिगणेन तुल्यम् श्रीद्वारकाचलपते
तव सुप्रभातम् नक्षत्रभूषणगणेन विराजमाना चन्द्रानना समुपसेव्य निशागता सा इत्युत्सुकेव विकसद्वदनाब्जिनीयम् श्रीद्वारकाचलपते तव सुप्रभातम् आगत्य कुत्रचिदिहैव गुतोऽपि रात्रिम् नीत्वोदिते विहितकाल्यविधीरवौ त्वाम् भक्तोऽभ्युपैति तव मङ्गलनाम गृह्णन् श्रीद्वारकाचलपते तव सुप्रभातम् अरविन्दविलसन्मधुगन्धबन्धुः मन्दानिलोऽपि वहति त्वदपाङ्गलेशम् प्राप्तुं शुभं व्यजनवीजनसेवनेन श्रीद्वारकाचलपते तव सुप्रभातम् सन्ध्यावधूस्तरसिजोत्थ मधुपहारमार्द्रद्विरेफ मृदुमङ्गलगानलक्ष्म्या रक्ताम्बरावहति रक्तमनास्वदर्थम् श्रीद्वारकाचलपते तव सुप्रभातम् बृन्दारक प्रवर बृन्द किरीट कोटि प्रत्युक्त दीप्तमणिरञ्जित पादपद्मम् सम्पाद्य भक्ति भरिता तव मोदते श्रीः श्रीद्वारकाचलपते तव सुप्रभातम् तार्ष्याहिराट्पवनजन्ममुखात्वदीयाम् आज्ञाम् कृपा सहचरीम् परिपालयन्ते सर्वाधिकस्थितिविशेषपरीप्स एव श्रीद्वारकाचलपते तव सुप्रभातम् मासद्वये प्रतिसमम् जनमोदयेतुम् ब्रह्मोत्सवम् समनुभूय महोज्ज्वलश्रीः लोके ह्यनन्यसमवैभव भाससे त्वम् श्रीद्वारकाचलपते तव सुप्रभातम् श्रीद्वारकाख्यमुनिमुख्यमुदङ्मुखम् त्वाम् ध्यायन्तमादरवशात् समनुग्रहीतुम् आविर्बभूविदै दक्षिणदिङ्मुखः सन् श्रीद्वारकाचलपते तव सुप्रभातम् उद्धृत्य वेदमुदधेः विदधे विधातु मोदं भवानिति हृदा खलु मीनरूपम् ध्यायन्ति संसृति सरित्पतिमग्नचेत्ताः श्रीद्वारकाचलपते तव सुप्रभातम् क्षीरार्णवभ्रमदहार्यमनल्पभारम् पृष्ठेन बिभ्रदमरप्रियकूर्मरूपम् भक्तास्तुवन्ति भववाधिनिवृत्तये त्वाम् श्रीद्वारकाचलपते तव सुप्रभातम् स्वर्णाक्षराक्षसवधाय विधाय रूपम् वाराहमभिरशनाम् दशनाङ्कुरेण धृत्वा रक्ष हि भवान् भगवन् दयाळो श्रीद्वारकाचलपते तव सुप्रभातम् प्रह्लादवत्सलतया नृहरिस्वरूपम् धृत्वा हिरण्यकशिपुम् हतवानसि त्वम् तामद्य दर्शय कृपाम् परमाम् श्रितेषु श्रीद्वारकाचलपते तव सुप्रभातम् पादैस्त्रिभिः त्रिभुवनम् निमिषे पुरा त्वम् नाथाधुना मम मनोऽपि तथा मिमीश्व इत्यर्थयामि तव वामनरूपमारात् श्रीद्वारकाचलपते
तव सुप्रभातम् क्षत्राभिमानदमना प्रतिमानवीर्यत् प्रोद्यत् प्रचण्ड परशूद्गद रक्तधारः रामोऽसि भार्गव इति प्रणमन्ति भक्ताः श्रीद्वारकाचलपते तव सुप्रभातम् तातस्य वाचमधिमौलिविधाय मालाम् हेलाविनिर्जितनिशाचर चक्रवर्तिः रामोऽसि सत्यमिति भक्तजनाश्रयन्ते श्रीद्वारकाचलपते तव सुप्रभातम् त्यक्त्वा सबन्धुवधदर्शनम् उत्सुकः सन्तीर्थाटनम् वितनुते स्मय आत्मशान्त्यै साक्षात् एव हलभृत्वमिति सुमन्ति श्रीद्वारकाचलपते तव सुप्रभातम् हत्वोद्धतान् शकुनिकं स सुयोधनादीन् कृत्वा युधिष्ठिरमथोत्तम सार्वभौमम् धर्मः त्वया पुनरिह प्रतिपादितोऽभूत् श्रीद्वारकाचलपते तव सुप्रभातम् कालुष्यकर्दमविशोषणपूषणः कल्की भवान् कलियुगे अवतरिष्यतीति धर्मोत्सुकसमुपतिष्ठत एष लोकः श्रीद्वारकाचलपते तव सुप्रभातम् वल्मीकमग्नवरभक्तमनोरथम् त्वम् सम्पादयन्तमभिधाय गिरौ वसंश्च वात्सल्यसिन्धुरिति दासजनाः स्तुवन्ति श्रीद्वारकाचलपते तव सुप्रभातम् श्रीद्वारकाचलमहाप्रभु सुप्रभातम् पापापहं पठति यः परमादरेण स्वश्रेयसं सकलमेष समश्रुतेऽत्र निःश्रेयसं च लभते परमं परत्र कमला विपुलाकर पद्मलसत् व्यजनानिललोलतरालकरुत् करुणारसपूरकरञ्चितदृक् विजयी भव शेषगिरीश विभो विधि सर्वमुखामरशेखरसत् विधुभानुमणीलसदङ्घ्रियुग शरणागत दीनजनावनभोः परया त्वरया परिपाहि विभो कमलातरुणीधरणीरमणि परिभूषित दक्षिणपार्श्वहरे कमनीयदया परयात्मदृश निरयास्तरसालभूतारय माम् अवनी जननी विपदशमनि गणनीयदया कमनीयतमा नवनीत समानमना दयितु हृदि तिष्ठति यस्य स पातु सदा अधिशेषनगम् अधिताधिभयम् विबुधाधिपमार्तदयाशरथिम् बुधसेव्यपदम् निजभक्तनिधिम् न विनाशरणम् प्रणतार्तिहरम् भवभीतिहरम् कविगीतकथम् स्तवनीयगुणम् रविचन्द्रदृशम् भव पङ्कजसम्भव जिष्णुनुतम् भुवि वादिवितम् न विनाशरणम्
पीतैर्भरितं परितापयुतं करिराट् परिरक्षण दक्षिणमां सुरलोकसरिज्झरधौतपद त्वदधीनमतिं विदधातु भवान्। न सुखं न धनं न यशः परमं न च गौरवमार्तशरण्यवृणे तव केवलदास्यरतिं निरतं वितराश्रितकल्पमहीज विभो। विखनो मुनिबोधितभव्यतमागमसिद्धविधानकृतार्चनया परितुष्टमनास्तकलेष्टद वेङ्कटनायक भासि सदा विजये। न जाने त्वदन्यं हिरण्यं जगत्याम् न जाने मदन्यं महापापिनं वा। अतो मत्समुद्धारतस्ते प्रतिष्ठा गरिष्ठा भवेन्मे स्थितिः स्याद्वरिष्ठा। पितुस्ते सुते मय्युपेक्षा न युक्ता प्रभोस्ते भुजिष्ये भवेत् सा न शस्ता। क्षमस्वास्य यत् जल्पितं चापलेन विभो वेङ्कटेश प्रसीद अमरेश। अज्ञानतो मया दोषाः चापल्येनापि ये कृताः क्षमस्वतानशेषांस्त्वं देहि भक्तिं स्थिरां त्वयि। पद्मावतीं सकललोकशरण्यमूर्तिं मूर्तामिवार्तिहरणाय दयां मुरारेः। श्रुत्यन्तगीतनिजवैभवसम्पदाढ्यां श्रीवेङ्कटेशमहिषीं शरणं प्रपद्ये। या मोहनैः निजकटाक्षविलासलेशैः कृत्वा वशं दयितमुत्कटपापिनोऽपि सन्तारयत्यखिलनारकयातनाभ्यः तां वेङ्कटेशदयितां शरणं प्रपद्ये। अत्युज्ज्वलाम्बरविभूषणपुष्पमालाभूषायितात्मतनुमाश्रितकल्पवल्ली श्रीद्वारकक्षितिभृदीश्वर धर्मपत्नी पद्मालयां मुहुरहं प्रणमामि मूर्ध्ना। श्रीमद्रघुप्रभुसुतेन महारथेन त्रेतायुगे सकलदिग्जयकाङ्क्षिणात्र आगत्य सेवितमशेषसुरेशमाद्यं शेषाद्रिशेखरमघं शरणं प्रपद्ये। वल्मीकगूढपदपद्ममुपाश्रितार्थं हर्तुं समानयत मामकमूर्तिमुच्छैः पद्मापुरह्रदगतां मुनिपूजितां तां सन्दिष्टवन्तमिति भक्तवशं प्रपद्ये। पद्मापुरह्रदमनोहर दिव्यमूर्त्या व्यक्तस्वयं त्वमिह लक्ष्मण संप्रयुक्तः। रामो यथा हलधरेण यथा स कृष्णः त्वां शेषशैलनिलयं शरणं प्रपद्ये। श्रीद्वारकाद्रिमकुटायितपादपद्मं गोदावरी विमलजीवन कृष्णवेण्योः
मध्ये स्थितां भुवमिमां विदधत्पुनीतां मन्दारशाखिनमहं कमपि प्रपद्ये वल्मीकवासमथ भक्तमनोनिवासं सम्प्राप्य चेतनजडान्तरवर्तितां स्वां सुव्यञ्जयन्तमथ षड्गुणविग्रहं तं श्रीद्वारकाद्रिनिलयं शरणं प्रपद्ये। रुद्रोद्रिजा प्रमथबृन्दनिषेव्यमाणः दिक्पालकैः सह भवद्वसतिं समेत्य प्रीत्या प्रमत्तमतिरेव हि पाति शश्वत् त्वामेव मादिविभवं शरणं प्रपद्ये। वेन् दुष्कृतं कटति खण्डयतीति लोकप्रख्यातनाम तव सार्धकमुच्चरद्भिः अन्तर्बहिश्च तव वैभवमीक्षमाणैः भक्तैः समर्चितपदं शरणं प्रपद्ये। नित्यायनाब्दऋतुमासमहोत्सवाद्यैः औखेयमार्गविहितैर्महितैर्प्रकारैः संसेव्यमानमतिलोकमहानुभावं श्रीद्वारकाद्रिशरणं शरणं प्रपद्ये। विद्वत्कविप्रवरगायकवादकाद्यैः सन्दर्शितेन निजकौशलवैभवेन मोदं बिभर्षि शिशुचेष्टितकैः पितेव त्वां सर्वलोकसुलभं शरणं प्रपद्ये। श्रीद्वारकाकुधरशेखरमादिदेवं कारुण्यपूर्णकमनीयकटाक्षवीक्षं तापत्रयोपशमनोत्कटशक्तिसारं स्तव्यं स्तव प्रियमहं शरणं प्रपद्ये। श्रीवेङ्कटेशमखिलार्थसुरद्रुमाभम् पद्मामनःसदनमिष्टमनोऽब्जभृङ्गम् मन्मानसान्तर तमस्ततिचण्डभानुम् पूनं पुराणपुरुषं शरणं प्रपद्ये। श्रीद्वारकाद्रिशिखराभरणायमानम् पद्मालया चरणमुद्रितबाहुमध्यम् वैखानसागमविधानसमर्च्यमानम् मानातिगाद्भुतपदम् शरणं प्रपद्ये। श्रीभूप्रिया शिशिरदृक्सुमदामदीव्यद्दिव्याङ्गरागसुषमा सुमनोहराङ्ग श्रीशेषशैलकृतवास रमानिवास श्रीवेङ्कटेश जगदीश नमो नमस्ते। श्रीवेङ्कटेश जगदीश नमो नमस्ते। मङ्गलं द्वारकक्ष्माभृद्गेहिने विश्वदेहिने
మంగళం వెంకటేశాయ భక్తాభీష్టవిధాయినే కృపాపీయూషశిశిరైః కటాక్షైరఖిలాం క్షితిం సదాహ్లాదయతే శ్రీమద్వెంకటేశాయ మంగళం అశేషభూధరత్వేపి శేషభూధరసేవినే బలినే మంగళం తేస్తు బలివిధ్వంసినే సదా ద్వారకార్చాంఘ్రిపద్మాయ శుభద్వారాయితాంఘ్రయే శ్రీశాయ జగదీశాయ వెంకటేశాయ మంగళం శ్రీభూసేవితపార్శ్వాయ శ్రితార్తిధ్వాంతభానవే పాపకక్షానలాయ శ్రీవెంకటేశాయ మంగళం సర్వామరశిరోరత్నకాంతిపూరాప్లుతాంఘ్రయే భూభారహరణాయాస్తు వెంకటేశాయ మంగళం వల్మీకమగ్నమౌనీంద్ర ద్వారకానుదిగ్దృక్షయ వికీర్ణపాదపద్మాయ వెంకటేశాయ మంగళం ప్రార్థితార్థప్రదానేన సర్వాన్ సమనుగృహ్ణతే ప్రదక్షిణ ప్రసన్నాయ వెంకటేశాయ మంగళం శేషాచల నివాసాయ దాసదోషహరాయ తే భూషాయితాయుధాయాస్తు శేషిణే మమ మంగళం మంగళం శ్రీమహీదేవీ సేవ్యమానాయ శార్ంగినే మంగళం పూర్ణకామాయ మంగళం మధువైరిణే దీనావన వినోదాయ జగన్నాథార్చితాంఘ్రయే ద్వారకాద్రినికేతాయ వెంకటేశాయ మంగళం మంగళాశాసనపరైః మదాచార్య పురోగమైః సర్వైశ్చ పూర్వైరాచార్యైః సత్కృతాయాస్తు మంగళం